अथ कवचस्तोत्रम्। अस्य श्रीदेवी कवचस्तोत्रमहामन्त्रस्य ब्रह्म ऋषिः अनुष्ठुप् महालक्ष्मीर्देवता। ह्रां बीजं, ह्रीं शक्तिः, ह्रूं कीलकं। श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानं। सौवर्णाम्बुजमध्यकां त्रिनयनां सौदामिनी सन्निभां शङ्खं चक्रवराभयं च ददधीम् इन्दोकलां बिभ्रतीं ग्रैवेयां गदहारकुण्डलधराम् आखण्डलाद्यैः स्तुतां ध्यायेद्विन्ध्यनिवासिनीं शशिमुखीं पार्श्वस्थपञ्चाननाम् शङ्खं चक्रमधो धनुश्च ददधीं विभ्रामिदां तर्जनीं वामे शक्तिमसिं शरान् कलयदिं तिर्यक्त्रिशूलं भुजैः सन्नद्धां विविधायुधैः परिवृतां मन्त्रीं कुमारी जनैः ध्यायेदिष्टवरप्रदां त्रिनयनां सिंहाधिरूढां शिवाम्। वाणीपतेर्वरविमोहितदुष्टदैत्यदर्पाहिदष्टमनुजारिकुलाहितानि तच्छृङ्गमध्यनटनेन विहन्यमाना रक्षां करोतु मम सा त्रिपुराधिवासा। शङ्खासिजापशरभिन्नकरां त्रिनेत्रां तिग्मेदरां शुकलया विलसत्किरीडां सिंहस्थितां ससुरसिद्धनुतां च दुर्गां दुर्वानिभां दुरितवर्गहारां नमामि। मार्कण्डेय उवाच। यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाज्ञातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रखण्डेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदा प्रोक्ता नवदुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्यगधोरणे विषमे दुर्गमे चैव भयार्ता शरणं गताः न तेषां जायते किञ्चित् अशुभं रणसङ्कटे नापतं तस्य पश्यामि शोकदुःखभयं नहि। यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रीर्यजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नैश्च शोभिताः दृश्यन्ते रथमारूढा देव्यः कोपसमन्विताः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेडकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्गायुधमनुत्तमं दैत्यानां देहनाशाय भक्तानाम् अभयाय च धारयन्त्यायुधानिद्धं देवानां च हिताय च
महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणे चैव वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद् वायव्यां मृगवाहिनी रक्षेदुदीच्यां कौबेरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्त्वाद्वैष्णवी तथा एवं दशदिशो रक्षेद् चामुण्डा शववाहना जया मे चाग्रतः पादु विजया पादु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योदिनी रक्षेद् उमामूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद्यशस्विनी नेत्रयोश्चित्रखण्डा च यमखण्डा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्विन्ध्यवासिनी कपालौ कालिका रक्षेद् कर्णमूले तु शाङ्गरी नासिकायां सुगन्धा च उत्तरोष्टे च चर्चिका अधरे च मुदकला जिह्वायां तु सरस्वती दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका खण्डिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुगं रक्षेद् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिःकण्ठे नलिकां नलकूबरी खड्गधारण्युभौ स्कन्धौ बाहुमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेद् अम्बिका चाङ्गुलीषु च नखान् शूलेश्वरी रक्षेद् कुक्षिं रक्षेन्नळेश्वरी स्तनौ रक्षेन्महालक्ष्मी मनःशोकविनाशिनी हृदयं ललितादेवी उदरं शूलधारिणी नाभिं च कामिनी रक्षेद् गुह्यं गुह्येश्वरी तथा भूतनाथा च मेढ्रं मे गुदं महिषवाहिनी कट्यां भगवती रक्षेद् जानुनी विन्ध्यवासिनी जङ्घे महाबला प्रोक्ता जानुमध्ये विनायकी गुल्फयोर्नारसिंही च पादपृष्ठे अमितौजसी पादाङ्गुली श्रीधरी च पादाधस्तलवासिनी नखान् दंष्ट्राकराळी च केशांशैवोर्ध्वकेशिनी रोमकूपाणि कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान्यस्थिमेधांसि पार्वती आन्द्राणि कालरात्री तु पित्तं च मकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालाम् अभेद्या सर्वसन्धिषु शुक्लं ब्रह्माणि मे रक्षेद् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मचारिणी प्राणापानौ तथा व्यानं समानो दानमेव च यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीं भार्यां रक्षतु भैरवी मार्गं क्षेमकरी रक्षेद्
विजया सर्वतस्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदिच्छेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्र हि गच्छति तत्र तत्रार्धलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तमाप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्य सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यां श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्ये चापराजितः जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चापि कृत्रिमं चापि यद्विषम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूजराख्यजराश्चैव जलजाश्चौपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताळा कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मनोन्नतिर्भवेद्राज्ञ तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले मनोन्नतिर्भवेद्राज्ञ तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं तिष्ठेत् सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः इति कवचम् इति नवाङ्गं समाप्तम् ॐ नमश्चण्डिकायै ॐ श्रीमहादेवी